इदं मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ्। ह्यः सायंकाले गुजरात राज्यस्य मुन्द्रा पोताश्रये एलपीजी वाहकपोतः शिवालिकः प्राप्तवान्। नवदेहल्यां पश्चिम एशिया विषये आयोजिते अन्तर्मन्त्रालयीय संवादे पट्टण पोत परिवहन मन्त्रालयस्य विशेष सचिवः राजेश कुमार सिंहः सूचितवान् यत् पोताश्रये प्राथमिक आधारेण स्थानं निश्चितं कृतं, येन सामग्री निक्षेपेण विलम्बः न भवेत्। तेन उक्तं यत् अन्यः भारतीयः पोतः नन्दादेवी अद्य आगमिष्यति। पेट्रोलियम मन्त्रालयस्य संयुक्त सचिवः सुजाता शर्मा सूचितवती यत् देशे खनिज तैलं पर्याप्त मात्रायाम् उपलब्धम् अस्ति, तथा च पेट्रोल पंप केन्द्रेषु तैलस्य न्यूनता नास्ति। राज्यसभायाः समाध्यक्षः जेपी नड्डा देशे सूचितस्य एलपीजी संकटकालस्य विषये कांग्रेस दलं राजनीतिं कुर्वन् अस्ति इति आरोपयन् वर्तमान संकटः भारतस्य कारणात् नास्ति, तस्य निर्माणे भारतस्य किमपि योगदानं नास्ति इति उक्तवान्। सः सभायै सूचितवान् यत् विद्यमानायाः अन्ताराष्ट्रिय परिस्थित्याः कारणात् संकटम् उद्भूतम् अस्ति। अस्य संकटकालस्य प्रतिक्रियारूपेण सर्वकारः विस्तृतं चर्चां कृत्वा परिस्थितिं स्पष्टतया व्याख्यापितवान्, परन्तु ते श्रोतुं न इच्छन्ति। इतः प्राक् शून्यहोराकाले विपक्षस्य नेता मल्लिकार्जुन खर्गे वर्यः सदने एलपीजी इत्यस्य विषयम् उपस्थापितवान्, तथा च संकटकालस्य निवारणार्थम् आवश्यकानि उपायनानि न स्वीकर्तुम् अपि आरोपितवान्। बिहार, ओडिशा, हरियाणा राज्येषु राज्यसभायाः 11 आसनानां कृते ह्यः मतदानं सम्पन्नम्। अधुना मतगणना प्रचलति। बिहार राज्यस्य 5 आसनेषु, ओडिशायाः 4 तथा च हरियाणायाः 2 आसनयोः कृते एतत् निर्वाचनम् अभवत्। इतः प्राक् विभिन्न राज्यानां 26 अभ्यर्थिनः निर्विरोधं राज्यसभायै निर्वाचिताः सन्ति। राज्यसभाया ह्यः नामाङ्कितं सदस्यं रंजन गोगोई वर्यं निवृत्तिः प्रदत्तं, यो हि ह्यः उच्चसदनस्य कार्यवधिं समापयत्। प्रातः 11 वादने यदा सभायाः आरम्भः अभवत्, तदा सभापतिना सीपी राधाकृष्ण वर्येण घोषणा एषा कृता। लोकसभायां 26-उत्तर-2000 वर्षस्य 27-उत्तर-2000 वर्षस्य च कृते रेल मन्त्रालयस्य अधीनम् अनुदान विषयेषु चर्चा समारब्धा। चर्चां प्रारभमाणः कांग्रेस दलस्य तारिक अनवरः आरोपयत् यत् सर्वकारः स्वलक्ष्याणां प्राप्तौ विफलः जातः। सः उक्तवान् यत् अमृत भारत स्टेशन योजनायाः अन्तर्गतं 37-उत्तर-1300 स्थानकेषु केवलं 6-उत्तर-100 स्थानेषु एव पुनर्विकासः कार्यं पूर्णं जातम्। अनवर महोदयः एतदपि आरोपयत् यत् सर्वकारः यात्रिसुरक्षायाः नाम्नि केवलं घोषणाः करोति, तथा च सः भारतीय रेलमार्गेषु वृत्तेः न्यूनतां प्रति चिन्तां प्रकटितवान्। अपरपक्षे भाजपेति दलस्य गणेश सिंहः उक्तवान् यत् गत 10 वर्षेषु रेल क्षेत्रे महत्वपूर्णं परिवर्तनं जातम्। सः अवदत् यत् 13-2000 वर्षे रेल आयव्ययकं केवलं 63,000 कोटि रूप्यकाणि आसीत्, यत् अधुना वर्धित्वा 2.78 लक्ष कोटि रूप्यकाणि अभवत्। निर्वाचन आयोगेन पश्चिम बंगाल राज्यस्य 4 वरिष्ठ अधिकारिणां तत्कालं स्थानान्तरं कृतम्। साहित्य अकादमी ह्यः 24 भारतीय भाषासु स्वकीयान् वार्षिक साहित्य अकादमी पुरस्कारान् अघोषयत्। हिंदी लेखिका ममता कालिया स्वस्य जीते जी इलाहाबाद इत्यस्य कृते, प्रसिद्धः नवतेज सरना महोदयः स्वस्य क्रिम्सन स्प्रिंग इति आंग्ल उपन्यासाय संस्कृत भाषायाः साधु भद्रेश दासः च साहित्य अकादमी पुरस्कारेण सम्मानिताः भविष्यन्ति। संस्कृति मंत्रालयानुसारम्
अस्मिन् वर्षे 8 काव्यपुस्तकानि, 4 उपन्यासाः, 6 कथासङ्ग्रहाः, 2 निबन्धौ च एतं सम्मानं प्राप्तवन्तः। एतदतिरिक्तम् एकं साहित्यिकसमालोचनम्, एकम् आत्मचरितं तथा 2 संस्मरणौ अपि पुरस्कारार्थं चितौ। प्रत्येकं विजेते 1 लक्षं रूप्यकाणि, एकः उत्कीर्ण ताम्रफलकः पुरस्काररूपेण मार्च मासस्य 31 दिनाङ्के एकस्मिन् विशेष समारोहे प्रदास्यते। ह्यः प्रातः ओडिशा राज्यस्य कटक नगरे स्थिते एससीबी आयुक्त आयुर्विज्ञान महाविद्यालयस्य आघात निवारण गहन चिकित्सा विभागे अग्निकाण्डेन न्यूनातिन्यूनं 10 रुग्णाः मृत्युमुपगताः। एषा दुर्घटना विद्युत् लघुपतनेन जाता इति आशङ्क्यते। येन चिकित्सालये भीतिः अभवत्। मुख्यमन्त्री मोहन चरण माझी महोदयः उक्तवान् यत् 7 रुग्णाः चिकित्साकक्षे एव मृताः, अन्ये च 3 तु अन्यत्र स्थानान्तरणं समये प्राणान् अत्यक्षुः। राष्ट्रपति द्रौपदी मुर्मू, उपराष्ट्रपति सीपी राधाकृष्णन् तथा प्रधानमन्त्री नरेन्द्र मोदी च एतस्यां घटनायां शोकं प्रकटितवन्तः। प्रधानमन्त्रिणा प्रधानमन्त्री राष्ट्रिय सहायता कोषात् मृतानां परिवारेभ्यः 2 लक्ष रूप्यकाणि, सममेव व्रणितेभ्यः 50,000 रूप्यकाणि दातुं घोषणा कृता। इति वार्ताः। धन्यवादाः।